Adishankara's Upadesha Sahasri, Chapter 1 to Chapter 14. As the shloka is too long for a single video, I have divided the entire shlokas into 4 parts. This is the first part. Adishankara's Upadesha Sahasri, Ganapati Dhyanam. शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमहागणाधिपतये नमः। गुरुध्यानं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्मा तस्मै श्रीगुरवे नमः। शिवादिगुरुभ्यो नमः। अथ आदिशंकरास् उपदेशसाहस्री चैप्टर 1 श्लोका 1। चैतन्यं सर्वगं सर्वं सर्वभूतगुहाशयं यत् सर्वविषयातीतं तस्मै सर्वविदे नमः। श्लोका 2। समापय्य क्रियाः सर्वा दाराज्ञाधानपूर्विकाः ब्रह्मविद्याम् अथेदानीं वक्तुं वेदः प्रचक्रमे। श्लोका 3। कर्माणि देहयोगार्थं देहयोगे प्रियाप्रिये ध्रुवे स्यातां ततो रागो द्वेषश्चैव ततः क्रियाः। श्लोका 4। धर्माधर्मौ ततो ज्ञास्य देहयोगस्तथा पुनः एवं नित्यप्रवृत्तोऽयं संसारश्चक्रवद्भृशम्। श्लोका 5। अज्ञानं तस्य मूलं स्याद् इति तद्धानमिष्यते ब्रह्मविद्यात आरब्धा ततो निःश्रेयसं भवेत्। श्लोका 6। विद्यैवाज्ञानहानाय न कर्म प्रतिकूलतः नाज्ञानस्य प्रहाणे हि रागद्वेषक्षयो भवेत्। श्लोका 7। रागद्वेषक्षयाभावे कर्मदोषद्भवं ध्रुवम् तस्मान् निःश्रेयसार्थाय विद्यैवात्र विधीयते। श्लोका 8। ननु कर्म तथा नित्यं कर्तव्यं जीवने सति विद्यायाः सहकारित्वं मोक्षं प्रतिहि तद्व्रजेत्। श्लोका 9। यथा विद्या तथा कर्म चोदितत्वा विशेषतः प्रत्यवायस्मृतेश्चैव कार्यं कर्म मुमुक्षुभिः। श्लोका 10। ननु ध्रुवफला विद्या नान्यत् किञ्चिदपेक्षते नाग्निष्ठोमो यथैवान्यद् ध्रुवकार्योऽप्यपेक्षते। श्लोका 11। तथा ध्रुवफला विद्या कर्म नित्यमपेक्षते इत्येवं केचिद् इच्छन्ति न कर्म प्रतिकूलतः। श्लोका 12। विद्यायाः प्रतिकूलं हि कर्म स्यात् साभिमानतः निर्विकारात्मबुद्धिश्च विद्येतीह प्रकीर्तिता। श्लोका 13। अहं कर्ता ममेदं स्याद् इति कर्म प्रवर्तते वस्त्वधीना भवेद् विद्या कर्तधीनो भवेद् विधिः। श्लोका 14। कारकाण्युपमृध्नाति विद्या बुद्धिमिवोषरे
तत्सत्यम् इति मादाय कर्म कर्तुं व्यवस्यति। श्लोका 15 विरुद्धत्वादतः शक्यं कर्म कर्तुं न विद्यया सहैवं विदुषा तस्मात् कर्म हेयं मुमुक्षुना। श्लोका 16 देहाद्यैः अविशेषेण देहिनो ग्रहणं निजम् प्राणिनां तदविद्योत्थं तावत् कर्म विधिर्भवेत्। श्लोका 17 नेति नेतीति देहादीन् अपोह्यात्मावशेषितः अविशेषात्मबोधार्थं तेना विद्या निवर्तिता। श्लोका 18 निवृत्ता सा कथं भूयः प्रसूयेत प्रमाणतः असत्येवा विशेषे हि प्रत्यगात्मनि केवले। श्लोका 19 न चेद् भूयः प्रसूयेत कर्ता भोक्तेति धीहि कथं सदस्मीति च विज्ञाने तस्माद्विद्या सहायिका। श्लोका 20 अत्यरेचयद् इत्युक्तो न्यासः श्रुत्यात एव हि कर्मभ्यो मानसान्तेभ्य एतावदिति वाजिनाम्। श्लोका 21 अमृतत्वं श्रुतं तस्मात् त्याज्यं कर्म मुमुक्षुभिः अग्निष्टोमवदित्युक्तं तत्रेदम् अभिधीयते। श्लोका 22 नैककारकसाध्यत्वात् फलान्यत्वाच्च कर्मणः विद्या तद्विपयीतातो दृष्टान्तो विषमो भवेत्। श्लोका 23 ऋष्यादिवत् फलार्थत्वात् अन्यकर्मोपबृंहणम् अग्निष्टोमस्त्वपेक्षेत विद्यान्यत् किमपेक्षते। श्लोका 24 प्रत्यवायस्तु तस्यैव यस्याहङ्कार इष्यते अहङ्कालफलार्थित्वे विद्येतेनात्मवेदिनः। श्लोका 25 तस्मादज्ञानहानाय संसारविनिवृत्तये ब्रह्मविद्या विधानाय प्रारब्धोपनिषत् द्वियम्। श्लोका 26 सदेरुपनिपूर्वस्य क्विपि चोपनिषद् भवेत् मन्दीकरणभावाच्च गर्भादेहे शातनात् तथा। चैप्टर् 2 श्लोका 1 प्रैषेद्धुमशक्यत्वान् नेति नेतीति शेषितम् इदं नाहमित्यद्धा प्रतिपद्यते। श्लोका 2 इदं धीरिदमात्मोत्था वाचारम्भज्ञगोचरा निषिद्धात्मोद्भवत्वात्सा न पुनर्मानतां व्रजेत्। श्लोका 3 पूर्वबुद्धिमबाधित्वा नोत्तरा जायते मतिः दृशिरेकः स्वयं सिद्धः फलत्वात् स न बाध्यते। श्लोका 4 इदं वनमतिक्रम्य शोकमोहादिदूषितम् वनाद् गन्धारको यद्वद् स्वमात्मानं प्रपद्यते। चैप्टर् 3 श्लोका 1 ईश्वरश्चेदनात्मा स्यान् नासावस्मीति धारयेत् आत्मा चेद् ईश्वरोऽस्मीति विद्यासान्यनिवर्तिका। श्लोका 2 आत्मनोऽन्यस्य चेत् धर्मा अस्थूलत्वादयो मताः अज्ञेयत्वेस्य किं तैः स्याद् आत्मत्वे
त्वन्यदिह्नुतिः श्लोका 3 मिथ्याध्यासनिषेधार्थम् ततो स्थूलादिगृह्यताम् परत्र चेन्निषेधार्थम् शून्यतावरणम् हि तत् श्लोका 4 बुभुत्सोर्यदि चान्यत्र प्रत्यगात्मन इष्यते अप्राणो ह्यमनाः शुभ्र इति चानर्थकं वचः चैप्टर 4 श्लोका 1 अहं प्रत्ययबीजं यदहं प्रत्ययवत् स्थितं नाहं प्रत्ययवन्युष्ठं कथं कर्म प्ररोहति श्लोका 2 दृष्टवच्छेत् प्ररोहः स्यान् नान्यकर्मा स इष्यते तन्निरोधे कथं तत् स्यात् पृच्छामो वस्तदुच्यताम् श्लोका 3 देहाद्यारम्भसामर्थ्यात् ज्ञानं सद्विषयं त्वयि अभिभूय फलं कुर्यात् कर्मान्ते ज्ञानमुद्भवेत् श्लोका 4 आरब्धस्य फले ह्येते भोगो ज्ञानं च कर्मणः अविरोधस्तयोर्युक्तो वैधर्म्यं चेतरस्य तु श्लोका 5 देहात्मज्ञानवज्ञानं देहात्मज्ञानबाधकम् आत्मन्येव भवेद्यस्य स नेच्छन्नपि मुच्यते चैप्टर 5 श्लोका 1 मूत्राशंको यथोदंको नाग्रहीद् अमृतं मुनिः कर्मनाशभयाज्जन्तोः आत्मज्ञानाग्रहस्तथा श्लोका 2 बुद्धिस्तश्चलतीवात्मा ध्यायतीव च दृश्यते नौगतस्य यथा वृक्षाः तद्वत् संसारविभ्रमः श्लोका 3 नौस्तस्य प्रतिलोम्येन नागानां गमनं यथा आत्मनः संसृतिस्तद्वद् ध्यायतीवेति हि श्रुतिः श्लोका 4 चैतन्यप्रतिबिम्बेन व्याप्तो बोधो हि जायते बुद्धेः शब्दादिनिर्भासस्तेन मोमुह्यते जगत् श्लोका 5 चैतन्याभासताहम् अस्त्यादर्थ्यं च तदस्य यत् इदम् अंशप्रहाणेन परः सोऽनुभवो भवेत् चैप्टर 6 श्लोका 1 छित्त्वा त्यक्तेन हस्तेन स्वयं नात्मा विशेष्यते तथा शिष्टेन सर्वेण येन येन विशेष्यते श्लोका 2 तस्मात् त्यक्तेन हस्तेन तुल्यं सर्वं विशेषणम् अनात्मत्वेन तस्माज्ञो मुक्तः सर्वविशेषणैः श्लोका 3 विशेषणम् इदं सर्वं ज्ञात आत्मन्यसद्भवेत् अविद्यास्तमतः सर्वं ज्ञात आत्मन्यसद्भवेत् श्लोका 4 ज्ञातैवात्मा सदा ग्राह्यो ज्ञेयम् उत्सृज्य केवलः अहम् इत्यपि यद्ग्राह्यं व्यपेताङ्गसमं हि तत् श्लोका 5 यावान् स्यादिदमंशो यः स स्वतोऽन्यो विशेषणम् विशेषप्रक्षयो यत्र सिद्धोऽज्ञश्चित्रगुर्यथा श्लोका 6 इदमंशोऽहम् इत्यत्र त्याज्यो नात्मेति पंडितैः अहं ब्रह्मेति शिष्टोंशो भूतपूर्वगतेर्भवेत् चैप्टर 7 श्लोका 1
बुद्ध्यारूढं सदा सर्वं दृश्यते यत्र तत्र वा मया तस्मात् परं ब्रह्म सर्वज्ञश्चास्मि सर्वगः। श्लोका 2 यथाम बुद्धिचाराणां साक्षी तद्वत्परेष्वपि नैवापोढुं न वादातुं शक्यस्तस्मात् परो ह्यहम्। श्लोका 3 विकारित्वम् अशुद्धत्वं भौतिकत्वं न चात्मनः अशेषबुद्धिसाक्षित्वाद् बुद्धिवच्चाल्पवेदना। श्लोका 4 मणौ प्रकाश्यते यद्वद् रक्ताध्याकारतातपे मयि संदृश्यते सर्वम् आतपेनेव तन्मया। श्लोका 5 बुद्धौ दृश्यं भवेद् बुद्धौ सत्यां नास्ति विपर्यये द्रष्टा यस्मात् सदा द्रष्टा तस्माद् द्वैतं न विद्यते। श्लोका 6 अविवेकात् पराभावं यथा बुद्धिरवेत् तथा विवेकात् तु परादन्यः स्वयं चापि न विद्यते। चैप्टर 8 श्लोका 1 चितिस्वरूपं स्वत एव मे मते रसादियोगस्तव मोहकारितः अतो न किञ्चित् तव चेष्टितेन मे फलं भवेत् सर्वविशेषहानतः। श्लोका 2 विमुच्य मायामयकार्यतामिह प्रशान्तिमाया ह्यसदीहितात् सदा अहं परं ब्रह्म सदा विमुक्तवत् तथा जमेकं द्वयवर्जितं यतः। श्लोका 3 सदा च भूतेषु समोऽस्मि केवलो यथा चखं सर्वगम् अक्षरं शिवम् निरन्तरं निष्कलमक्रियं परं ततो न मेस्तीह फलं तवेहितैः। श्लोका 4 अहं ममैको न तदन्यदिश्यते तथा न कस्याप्यहम् अस्म्यसङ्गतः असङ्गरूपोऽहमतो न मे त्वया कृतेन कार्यं तव चाद्वयत्वतः। श्लोका 5 फले च हेतौ च जनो विषक्तवानिति प्रचिन्याहमतो विमोक्षणे जनस्य संवादमिमं प्रक्लप्तवान् स्वरूपतत्त्वार्थविबोधकारणम्। श्लोका 6 संवादमेतं यदि चिन्तयेन् नरो विमुच्यते अज्ञानमहाभयागमात् विमुक्तकामश्च तथा जनः सदा चरत्यशोकः सम आत्मवित् सुखी। चैप्टर 9 श्लोका 1 सूक्ष्मता व्यापिते ज्ञेये गन्धादेरुत्तरोत्तरम् प्रत्यगात्मावसानेषु पूर्वपूर्वप्रहाणतः। श्लोका 2 शरीरा पृथिवी तावद् यावद् बाह्या प्रमाणतः अबाधीनि च तत्त्वानि तावद् ज्ञेयानि कृत्स्नशः। श्लोका 3 वायुवादीनां यथोत्पत्तेः पूर्वं खं सर्वगं तथा अहमेकः सदा सर्वश्चिन्मात्रः सर्वगोद्वयः। श्लोका 4 ब्रह्माद्याः स्थावरान्ता ये प्राणिनो मम पूः स्मृताः कामक्रोधादयो दोषा जायेरन्मे कुतोऽन्यतः। श्लोका 5 भूतदोषैः सदा स्पृष्टं सर्वभूतस्थमीश्वरम् नीलं व्योम यथा बालो दुष्टं मां वीक्षते जनः। श्लोका 6
मच्चैतन्यावभावस्य त्वात् सर्वप्राणिधियां सदा पूर्वमम प्राणिनः सर्वे सर्वज्ञस्य विपाप्मनः। श्लोका 7 जनिमज्ञानविज्ञेयं स्वप्नज्ञानवदिष्यते नित्यं निर्विषयं ज्ञानं तस्माद् द्वैतं न विद्यते। श्लोका 8 ज्ञातुर्ज्ञातिर्हि नित्योक्ता सुषुप्ते त्वन्यशून्यतः जाग्रज्ञातिस्त्वविद्यातस्तद्ग्राह्यं चासदिश्यताम्। श्लोका 9 रूपवत्वाध्यसत्त्वान्न दृष्ट्या देहे कर्मता यथा एवं विज्ञानकर्मत्वं भूम्नो नास्तीति गम्यते। चैप्टर 10 श्लोका 1 दृशिस्वरूपं गगनोपमं परं सकृद्विभातं त्वजमेकमक्षरम् अलेपकं सर्वगतं यदद्वयं तदेव चाहं सततं विमुक्त ओम्। श्लोका 2 दृशिस्तु शुद्धोऽहम् अविक्रयात्मको न मेऽस्ति कश्चित् विषयः स्वभावतः पुरस्तिरश्चोर्ध्वमधश्च सर्वतः सुपूर्णभूमा त्वज आत्मनि स्थितः। श्लोका 3 अजोमरश्चैव तथा जरोमृतः स्वयं प्रभः सर्वगतोऽहमद्वयः न कारणं कार्यमतीव निर्मलः सदैव तृप्तश्च ततो विमुक्त ओम्। श्लोका 4 सुषुप्तजारत् स्वपतश्च दर्शनं न मेऽस्ति किञ्चित् स्वमिवेह मोहनम् स्वतश्च तेषां परतोऽप्यस्तत्त्वतः तुरीय एवास्मि सदा दृगद्वयः। श्लोका 5 शरीरबुद्धीन्द्रिय दुःखसन्ततिः न मे न चाहं मम निर्विकारतः असत्त्वहेतोश्च तथैव सन्तते रसत्वमस्याः स्वपतो हि दृश्यवत्। श्लोका 6 इदं तु सत्यं मम नास्ति विक्रिया विकारहेतुः न हि मे द्वयत्वतः न पुण्यपापे न च मोक्षबन्धने न चास्ति वर्णश्रमता शईरतः। श्लोका 7 अनादितो निर्गुणतो न कर्म मे फलं च तस्मात् परमोऽहमद्वयः यथा नभः सर्वगतं न लिप्यते तथा ह्यहं देहगतोऽपि सूक्ष्मतः। श्लोका 8 सदा च भूतेषु समोऽहमीश्वरः क्षराक्षराभ्यां परमो ह्यतोत्तमः परात्मतत्त्वश्च तथा द्वयोऽपि सन् विपर्ययेणाभिवृतस्त्वविद्यया। श्लोका 9 अविद्यया भावनया च कर्मभिर्विविक्त आत्मा व्यवधिः सुनिर्मलः दृगादिशक्तिप्रचितोऽहमद्वयः स्थितः स्वरूपे गगनं यथाचलम्। श्लोका 10 अहं परं ब्रह्मा विनिश्चयात्मधृङ् न जायते भूय इति श्रुतेर्वचः न चैव बीजे त्वसति प्रजायते फलं न जन्मास्ति ततो ह्यमोहता। श्लोका 11 ममेदमित्थं च तवाद ईदृशं तताहमेवं न परोऽपि चान्यथा विमूढथैवस्य जनस्य कल्पना सदा समे ब्रह्मणि चाद्वये शिवे। श्लोका 12
यदद्वयं ज्ञानमतीव निर्मलं महात्मनां तत्र न शोकमोहतां तयोरभावे न हि कर्मजन्मवां भवेदयं वेदविदां विनिश्चयः। श्लोका 13 सुषुप्तवज्जागृति यो न पश्यति द्वयं तु पश्यन्नपि चाद्वयतः तथा च कुर्वन्नपि निष्क्रियश्च यः स आत्मविन् नान्य इतीह निश्चयः। श्लोका 14 इतीदमुक्तं परमार्थदर्शनं मया हि वेदान्त विनिश्चितं परम् विमुच्यतेऽस्मिन् यदि निश्चितो भवेन् न लिप्यते व्योमवदेव कर्मभिः। चैप्टर 11 श्लोका 1 ईक्षितृत्वं स्वतः सिद्धं जन्तूनां च ततोऽन्यथा अज्ञानादित्यतोऽन्यत्वं तदसीति निवर्त्यते। श्लोका 2 एतावध्यमृतत्वं न किञ्चिदन्यत् सहायकम् ज्ञानस्येति ब्रुवच्छास्त्रं सलिङ्गं कर्म बाधते। श्लोका 3 सर्वेषां मनसो वृत्तं अविशेषेण पश्यतः तस्य मे निर्विकारस्य विशेषः स्यात् कथञ्चन। श्लोका 4 मनोवृत्तं मनश्चैव स्वप्नवज्जागृतीक्षितुः सम्प्रसादे द्वयासत्वात् चिन्मात्रः सर्वगोद्वयः। श्लोका 5 स्वप्नः सत्यो यथा बोधाद् देहात्मत्वं तथैव च प्रत्यक्षादेहे प्रमाणत्वं जाग्रत् स्यादात्मवेदनात्। श्लोका 6 व्योमवत् सर्वभूतस्थो भूतदोषैर्विवर्जितः साक्षी चेता गुणः शुद्धो ब्रह्मैवास्मीति केवलः। श्लोका 7 नामरूपक्रियाभ्योऽन्यो नित्यमुक्तस्वरूपवान् अहमात्मा परं ब्रह्म चिन्मात्रोऽहं सदाद्वयः। श्लोका 8 अहं ब्रह्मास्मि कर्ता च भोक्ता चास्मीति ये विदुः ते नष्टा ज्ञानकर्मभ्यां नास्तिकाः स्युः न संशयः। श्लोका 9 धर्माधर्मफलैर्योग इष्टो यथात्मनः शास्त्राद् ब्रह्मत्वम् अप्यस्य मोक्षो ज्ञानात् तथेष्यताम्। श्लोका 10 या माहारा जनाध्यास्ता वासनाः स्वप्नदर्शिभिः अनुभूयन्त ये वेह ततोऽन्यः केवलोदृशिः। श्लोका 11 कोशादिव विनिष्कृष्टः कार्यकारणवर्जितः यथासिर्दृश्यते स्वप्ने तद्वद्बोद्धा स्वयं प्रभः। श्लोका 12 आपेशात् प्रतिबुद्धस्य यस्य स्वाभाविकं पदम् उक्तं नेत्यादिवाक्येन कल्पितस्यापनेतृणा। श्लोका 13 महाराजादयो लोका मयि यद्वत् प्रकल्पिताः स्वप्ने तद्वद्द्वयं विद्याद् रूपं वासनया सह। श्लोका 14 देहलिङ्गात्मना कार्या वासनारूपिणा क्रिया नेति नेत्यात्मरूपत्वान् न मे कार्या क्रिया क्वचित्। श्लोका 15 न ततोऽमृतता शास्ति
कर्मणो ज्ञानहेतुतः मोक्षस्य ज्ञानहेतुत्वान् न तदन्यद् अपेक्षते। श्लोका 16 अमृतं चाभयं नार्थं नेतीत्यात्मा प्रियो मम विपरीतमतोऽन्यद्यत् त्यजेत् तत्सक्रियं ततः। चैप्टर 12 श्लोका 1 प्रकाशस्थं यथा देहं सालोकम् अभिमन्यते द्रष्ट्राभासं तथा चित्तं द्रष्टाहम् इति मन्यते। श्लोका 2 यदेव दृश्यते लोके तेनाभिन्नत्वमात्मनः प्रपद्यते ततो मूढः तेनात्मानं न विन्दति। श्लोका 3 दशमस्य नवात्मत्व प्रतिपत्तिवदात्मनः दृश्येषु तद्वदेवायं मूढो लोको न चान्यथा। श्लोका 4 त्वं कुरु त्वं तदेवेति प्रत्ययावेककालिकौ एकनीडौ कथं स्यातां विरुद्धौ न्यायतो वद। श्लोका 5 देहाभिमानिन् दुःखं नादेहस्य स्वभावतः स्वापवत् तत्प्रहाणाय तत्त्वम् इति उच्यते दृशेः। श्लोका 6 दृशेच्छाया यथारूढा मुखच्छायेव दर्शने पश्यंस्तं प्रत्ययं योगी दृष्ट आत्मेति मन्यते। श्लोका 7 तं च मूढं च यद्यन्यं प्रत्ययं वेत्ति नो दृशेः स एव योगिनां श्रेष्ठो नेतरः स्यान् न संशयः। श्लोका 8 विज्ञातेर्यस्तु विज्ञाता स त्वम् इत्युच्यते यतः स स्याद् अनुभवस्तस्य तथोऽन्योऽनुभवो मृषा। श्लोका 9 दृशिरूपे सदा नित्ये दर्शनादर्शने मयि कथं स्यातां ततो नान्य इष्यतेऽनुभवस्ततः। श्लोका 10 यत्स्थस्तापो रवेर्देहे दृशेः स विषयो यथा सत्त्वस्थः तद्वदेवेह दृशेः स विषयस्तथा। श्लोका 11 प्रतिषिद्धेदमंशो ज्ञः खमिवैकरसोऽद्वयः नित्यमुक्यस्तथा शुद्धः सोऽहं ब्रह्मास्मि केवलः। श्लोका 12 विज्ञातुर्नैव विज्ञाता परोऽन्यः सम्भवत्यतः विज्ञाताहं परो मुक्तः सर्वभूतेषु सर्वदा। श्लोका 13 यो वेदालुप्तदृष्टित्वम् आत्मनो कर्तृतां तथा ब्रह्मवित्वं तथा मुक्त्वा स आत्मज्ञो न चेतरः। श्लोका 14 ज्ञातैवाहम् अविज्ञेयः शुद्धो मुक्तः सदेत्यपि विवेकी प्रत्ययो बुद्धेः दृश्यत्वान् नाशवत्वतः। श्लोका 15 अलुप्ता त्वात्मनो दृष्टिः नोत्पाद्या कारकैर्यतः दृश्यया चान्यया दृष्ट्या जन्यतास्याः प्रकल्पिता। श्लोका 16 देहात्मबुद्धपेक्षत्वाद् आत्मनः कर्तृता मृषा नैव किञ्चित् करोमीति सत्या बुद्धिः प्रमाणजा। श्लोका 17 कर्तृत्वं कारकापेक्षं
अकर्तृत्वं स्वभावतः कर्ता भोक्तेति विज्ञानं वृषैवेति सुनिश्चितम्। श्लोका 18 एवं शास्त्रानुमानाभ्यां स्वरूपे वगते सति नियोज्योऽहमिति ह्येषा सत्या बुद्धिः कथं भवेत्। श्लोका 19 यथा सर्वान्तरं व्योम व्योम्नोऽपि अभ्यन्तरो ह्यहम् निर्विकारोऽचलः शुद्धो जरो मुक्तः सदाद्वयः। चैप्टर 13 श्लोका 1 अचक्षुष्ट्वान् न दृष्टिर्मे तथा श्रोतस्य का श्रुतिः अवाक्त्वान् न तु वक्तिः स्यात् अमनस्त्वान् मतिः कुतः। श्लोका 2 अप्राणस्य न कर्मास्ति बुद्धभावे न वेदिता विद्या विद्ये ततो नस्तः चिन्मात्रज्योतिषो मम। श्लोका 3 नित्यमुक्तस्य शुद्धस्य कूटस्थस्य विचालिनः अमृतस्याक्षरस्यैवम् अशरीरस्य सर्वदा। श्लोका 4 जिगत्सा वा पिपासा वा शोकमोहौ जरामृती न विद्यन्ते शरीरत्वाद् व्योमवद् व्यापिनो मम। श्लोका 5 अस्पर्शत्वान् न मे स्पृष्टिः नाजिह्वत्वाद् रसज्ञता नित्यविज्ञानरूपस्य ज्ञानाज्ञाने न मे सदा। श्लोका 6 या तु स्यान् मानसी वृत्तिः चाक्षुष्का रूपरञ्जना नित्यमेवात्मनो दृष्ट्या नित्यया दृश्यते हि सा। श्लोका 7 तथान्येन्द्रिययुक्ताया वृत्तयो विषयांजनाः स्मृतिरागादिरूपा च केवलान्तर्मनस्यपि। श्लोका 8 मानस्यस्तद्वदन्यस्य दृश्यन्ते स्वप्नवृत्तयः द्रष्टुः दृष्टिस्तथो नित्या शुद्धानन्ता च केवला। श्लोका 9 अनित्या सा विशुद्धेति गृह्यतेऽत्र विवेकतः सुखी दुःखी तथा चाहं दृश्ययोपाधिभूतया। श्लोका 10 मूढया मूढ इत्येवं शुद्धया शुद्ध इत्यपि मन्यते सर्वलोकोऽयं येन संसारं रुच्छति। श्लोका 11 अचक्षुष्ट्वादिशास्त्रोक्तं सबाह्याभ्यन्तरं ह्यजम् नित्यमुक्तम् इहात्मानं मुमुक्षुश्चेत् सदा स्मरेत्। श्लोका 12 अचक्षुष्ट्वादिशास्त्राच्च नेन्द्रियाणि सदा मम अप्राणो ह्यमनाः शुभ्र इति चाथर्वणे वचः। श्लोका 13 शब्दादीनामभावश्च श्रूयते मम काठके अप्राणो ह्यमना यस्माद् अविकारी सदा ह्यहम्। श्लोका 14 विक्षेपो नास्ति तस्मान्मे न समाधिस्ततो मम विक्षेपो वा समाधिर्वा मनसः स्याद् विकारिणः। श्लोका 15 अमनस्कस्य शुद्धस्य कथं तत्स्याद् द्वयं मम अमनस्त्वा विकारित्वे विदेहव्यापिनो मम। श्लोका 16 इत्येतद् यावदज्ञानं तावत् कार्यं ममाभवत् नित्यमुक्तस्य शुद्धस्य
बुद्धस्य च सदा मम। श्लोक 17 समाधिर्वा समाधिर्वा कार्यं वान्यत् कुतो भवेत् मां हि ध्यात्वा च बुद्धा च मन्यन्ते कृतकृत्यताम्। श्लोक 18 अहं ब्रह्मास्मि सर्वोऽस्मि शुद्धो बुद्धोऽसितः सदा अजः सर्वग एवाहम् अजरश्चामृतोक्षयः। श्लोक 19 मदन्यः सर्वभूतेषु बोद्धा कश्चिन्न विद्यते कर्माध्यक्षश्च साक्षी च चेता नित्यो गुणोद्वयः। श्लोक 20 न सच्चाहं न चासच्च नो भयं केवलः शिवः न मे सन्ध्या न रात्रिर्वा नाहर्वा सर्वदा दृशेः। श्लोक 21 सर्वमूर्तिवियुक्तं यद् यथाखं सूक्ष्ममद्वयम् तेनाप्यस्मि विना भूतं ब्रह्मैवाहं तथाद्वयम्। श्लोक 22 ममात्मास्य त आत्मेति भेदो व्योम्नो यथा भवेत् एकस्य सुषिभेदेन तथा मम विकल्पितः। श्लोक 23 भेदो भेदस्तथा चैको नाना चेति विकल्पितम् ज्ञेयं ज्ञाता गतिर्गन्ता मय्येकस्मिन् कुतो भवेत्। श्लोक 24 न मे हेयं न चादेयम् अविकारी यतो ह्यहम् सदा मुक्तस्तथा शुद्धः सदा बुद्धो गुणोद्वयः। श्लोक 25 इत्येवं सर्वदात्मानं विद्यात् सर्वं समाहितः विदित्वा मां स्वदेहस्थं ऋषिर्मुक्तो ध्रुवो भवेत्। श्लोक 26 कृतकृत्यश्च सिद्धश्च योगी ब्राह्मण एव च यदैवं वेद तत्त्वार्थम् अन्यथा ह्यात्मः भवेत्। श्लोक 27 वेदार्थो निश्चितो ह्येष समासेन मयोदितः सन्न्यासिभ्यः प्रवक्तव्यः शान्तेभ्यः शिष्टबुद्धिनाम्। चैप्टर 14 श्लोक 1 स्वप्नस्मृत्योर्घटाद्देर्हि रूपाभासः प्रदृश्यते पुरा नूनं तदाकारा धीर्दृष्टेत्यनुमीयते। श्लोक 2 भिक्षामअन् यथा स्वप्ने दृष्टो देहो न स स्वयं जाग्रद्दृश्यात् तथा देहाद् द्रष्टृत्वाद् अन्य एव सः। श्लोक 3 मूषासिक्तं यथा ताम्रं तन्निभं जायते तथा रूपादीन् व्याप्नुवच्चित्तं तन्निभं दृश्यते ध्रुवम्। श्लोक 4 व्यञ्जको वा यथा लोको व्यङ्ग्यस्याकारतामियात् सर्वार्थव्यञ्जकत्वाद् धीरर्थाकारा प्रदृश्यते। श्लोक 5 धीरेवार्थस्वरूपा हि पुंसा दृष्टा पुरापि च न चेत् स्वप्ने कथं पश्येत् स्मरतो वाकृतिः कुतः। श्लोक 6 व्यञ्जकत्वं तदेवास्य रूपाध्याकारदृश्यता द्रष्टृत्वं च दृशेस्तद्वद् व्याप्तिः स्याद्धिय उद्भवे। श्लोक 7 चिन्मात्रज्योतिषा सर्वाः सर्वदेहेषु बुद्धयः मया यस्मात् प्रकाश्यन्ते
सर्वस्यात्मा ततो ह्यहम्। श्लोका 8 करणं कर्म कर्ता च क्रिया स्वप्ने फलं च धीः। जाग्रत्येवं यतो दृष्टा द्रष्टा तस्मात् ततोऽन्यथा। श्लोका 9 बुद्ध्यादीनामनात्मत्वं हेयोपादेयरूपतः हानोपादानकर्तात्मा न त्याज्यो न च गृह्यते। श्लोका 10 सबाह्याभ्यन्तरे शुद्धे प्रज्ञानैकरसे घने बाह्यमाभ्यन्तरं चान्यत् कथं हेयं प्रकल्प्यते। श्लोका 11 य आत्मा नेति नेतीति परापोहेन शेषितः स चेद् ब्रह्मविदात्मेष्टो यतेतातः परं कथम्। श्लोका 12 अशनायाध्यतिक्रान्तं ब्रह्मैवास्मि निरन्तरं कार्यवान् स्यां कथं चाहं विमृशे देवमञ्जसा। श्लोका 13 पारगस्तु यथा नद्याः तत्स्थः पारं यियासति आत्मज्ञश्चेत् तथा कार्यं कर्तुम् अन्यदिहेच्छति। श्लोका 14 आत्मज्ञस्यापि यस्य स्याद् धानोपादानता यदि अमोक्षार्हः स विज्ञेयो वान्तोऽसौ ब्रह्मणा ध्रुवम्। श्लोका 15 सादित्यं हि जगत्प्राणः तस्मान्नाहर्निशैव वा प्राणज्ञस्यापि न स्यातां कुतो ब्रह्मविदो द्वये। श्लोका 16 न स्मरत्यात्मनो ह्यात्मा विस्मरेद् वाप्यलुप्तचित् मनोऽपि स्मरतीत्येतज्ज्ञानम् अज्ञानहेतुजम्। श्लोका 17 ज्ञातुर्ज्ञेयः परो ह्यात्मा सो विद्या कल्पितः स्मृतः अपोढे विद्यया तस्मिन् रज्ज्वां सर्प इवाद्वयः। श्लोका 18 कर्तृकर्मफलाभावात् सबाह्याभ्यन्तरं ह्यजम् ममाहं चेति यो भावः तस्मिन् कस्य कुतो भवेत्। श्लोका 19 आत्मा ह्यात्मीय इत्येष भावो विद्या प्रकल्पितः आत्मैकत्वे ह्यसौ नास्ति बीजाभावे कुतः फलम्। श्लोका 20 द्रष्टृश्रोतृ तथा मंत्र विज्ञात्रेव तदक्षरम् द्रष्ट्राध्यन्यन् न तद्यस्मात् तस्माद् द्रष्टाहमक्षरम्। श्लोका 21 स्थावरं जङ्गमं चैव द्रष्टृत्वादिक्रियायुतं सर्वम् अक्षरमेवातः सर्वस्यात्माक्षरं त्वहम्। श्लोका 22 अकार्यशेषमात्मानम् अक्रियात्मक्रियाफलम् निर्ममं निरहङ्कारं यः पश्यति स पश्यति। श्लोका 23 ममाहङ्कार यत्नेच्छाः शून्या एव स्वभावतः आत्मनीति यदि ज्ञातमाध्वं स्वस्ताः किमीहितैः। श्लोका 24 योऽहं कर्तारम् आत्मानं तथा वेत्तारमेव यः वेत्थनात्मज्ञ एवासौ योऽन्यताज्ञः स आत्मवित्। श्लोका 25 यथान्यत्वेऽपि तादात्म्यं देहादिष्वात्मनो मतम् तथा कर्तुरविज्ञानात् फलकर्मात् मतात्मनः। श्लोका 26 दृष्टिः श्रुतिर्मतिर्ज्ञातिः
स्वप्ने दृष्टा जनैः सदा तासाम् आत्मस्वरूपत्वादतः प्रत्यक्षतात्मनः। श्लोका 27। परलोकभयं यस्य नास्ति मृत्युभयं तथा तस्यात्मज्ञस्य शोच्याः स्युः स ब्रह्मेन्द्र अपीश्वराः। श्लोका 28। ईश्वरत्वेन किं तस्य ब्रह्मेन्द्रत्वेन वा पुनः तृष्णा चेत् सर्वताश्चिन्ना सर्वदैन्योद्भवा शुभा। श्लोका 29। अहम् इत्यात्मधीर्या च मम्मेत्त्वात्मीयधीरपि अर्थशून्ये यदा यस्य स आत्मज्ञो भवेत् तदा। श्लोका 30। बुद्ध्यादौ सत्युपादौ च तथा सत्यविशेषता यस्य चेदात्मनो ज्ञाता तस्य कार्यं कथं भवेत्। श्लोका 31। प्रसन्ने विमले व्योम्नि प्रज्ञानैकरसे द्वये उत्पन्नात्मधियो ब्रूत किमन्यत् कार्यमिष्यते। श्लोका 32। आत्मानं सर्वभूतस्थममित्रं चात्मनोऽपि यः पश्यन्निच्छत्यसौ नूनं शीतीकर्तुं विभावसुम्। श्लोका 33। प्रज्ञा प्राणानुकार्यात्मा छायेवाक्षादिगोचरः ध्यायति वेति चोक्तो हि शुद्धो मुक्तः स्वतो हि सः। श्लोका 34। अप्राणस्यामनस्कस्य तथा संसर्गिणो दृशेः व्योमवद् व्यापिनो ह्यस्य कथं कार्यं भवेन्मम। श्लोका 35। असमाधिं न पश्यामि निर्विकारस्य सर्वदा ब्रह्मणो मे विशुद्धस्य शोध्यं चान्यद्विपाप्मनः। श्लोका 36। गन्तव्यं च तथैवाहं सर्वगस्याचलस्य च नोर्ध्वं नाधस्थिरो वापि निष्कलस्य गुणत्वतः। श्लोका 37। चिन्मात्रज्योतिषो नित्यं तमस्तस्मिन्न विद्यते कथं कार्यं ममैवाद्य नित्यमुक्तस्य शिष्यते। श्लोका 38। अमनस्कस्य का चिन्ता क्रियावानिन्द्रियस्य का अप्राणो ह्यमनाः शुभ्र इति सत्यं श्रुतेर्वचः। श्लोका 39। अकालत्वाद देशत्वाद् अधिकत्वादनिमित्तः आत्मनो नैव कालतेरपेक्षा ध्यायतः सदा। श्लोका 40। यस्मिन् देवाश्च वेदश्च पवित्रं कृत्स्नमेकतां व्रजेत् तन्मानसं तीर्थं यस्मिन् स्नात्वामृतो भवेत् न चास्ति शब्दादिरनन्यवेदनः परस्परेणापि न चैव दृश्यते परेण दृश्यास्तु यथा रसादयस्तथैव दृश्यत्वत एव दैहिकाः। श्लोका 42। अहं ममेत्येषण यत्नविक्रियाः सुखादयस्तद्वदिह प्रदृश्यतः दृश्यत्वयोगाच्छ परस्परेण तेन दृश्यतां यान्ति तथो परो भवेत्। श्लोका 43। अहं क्रियाध्या हि समस्तविक्रिया सकर्तृका कर्मफलेन संहिता चितिस्वरूपेण समन्ततोऽर्कवत् प्रकाश्यमानासिततात्मनो ह्यतः। श्लोका 44। दृशिस्वरूपेण हि सर्वदेहिनां वियद् यथा व्याप्यमनांस्यवस्थितः अतो न तस्मादपरोऽस्ति वेदिता परोऽपि तस्मादत एक ईश्वरः।
श्लोका 45 शरीरबुद्ध्योर्यदि चान्यदृश्यत निरात्मवादाः सुनिराकृता मया परश्च सिद्धो ह्यविशुद्धिकर्मतः सुनिर्मलः सर्वगतोऽसितोऽद्वयः श्लोका 46 घटादिरूपं यदि ते न गृह्यते मनः प्रवृत्तं बहुधा स्ववृत्तिभिः अशुद्धचिद्रूपविकारदोषता मतेर्यथा वारयितुं न पार्यते श्लोका 47 यथा विशुद्धं गगनं निरन्तरं न सज्जते नापि च लिप्यते तथा समस्तभूतेषु सदैव तेष्वयं समः सदात्मा ह्यजरोमरो भयः श्लोका 48 अमूर्तमूर्तानि च कर्मवासनां दृशिस्वरूपस्य बहिः प्रकल्पिताः अविद्यया ह्यात्मनि मूढदृष्टिभिरपोह्य नेतीति अवशेषितो दृशिः श्लोका 49 प्रबोधरूपं मनसोऽर्थयोगजं स्मृतौ च सुप्तस्य च दृश्यतेऽर्थवत् तथैव देहप्रतिमानतः पृथग् दृशेः शरीरं च मनश्च दृश्यतः श्लोका 50 स्वभावशुद्धे गगने घनादिके मले पायते सति चाविशेषता यथा च तद्वच्छ्रुतिवारितद्वये सदा विशेषो गगनोपमे दृशौ।